अथ पुरुष सूक्तम् हरिः ओम सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपातः स भूमिकु सर्वतः स्पृत्वा त्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुन् सर्वं जद्भूतं जच्च भाव्यम् उतामृतत्वस्येषानो जदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदेत् पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माज्जज्ञात् सर्वहूतः संभृतं प्रेखदाज्यम् पशुस्तांश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माज्जज्ञात् सर्वहूतरेचः सामानि जग्निरे छन्दागुसि जग्निरे तस्माज्जस्तस्मादजायत तस्मादश्वा अजायन्त जे के चोभयादतः गावोह जग्निरे तस्माद्जाता अजावयः तं जग्नं वरेः क्षिप्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारेखयश्च जे चत्पुरुखं व्यदधुः कतिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहू किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वेषः पद्भ्याङ्गुशूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षघोशीर्ष्णोद्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकां अकल्पयन् चत्पुरुखेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यं गृह्म इद्मः शरद्धविः सप्तास्यासन् परिधयश्रीः सप्तसमिधः क्रेताः देवा जज्ञन् तन्वाना अबध्नन् पुरुखं पशुं जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमानः सचन्त्र जत्र पूर्वे साध्याः सन्ति देवाः